भूतप्रेतपिशाच नवग्रहदोषपरिहारार्दं सर्वकार्यसिद्धिकी ॐ श्री आञ्जनेय अष्टोत्तरशतनामावले मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूदमुख्यम् श्रीरामदूतं शिरसा नमामि ॐ श्री आञ्जनेयाष्टोत्तरशतनामावली ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवी नमः ॐ मुद्राप्रदायकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमुक्त्रे नमः ॐ रक्षोविध्वंसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशकाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वतन्त्रात्मिकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ं कपिसेनानायकाय नमः ॐ भविष्यच्चतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धलम्बमान शिखोज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोक्त्रे नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ओं सीताशोकनिवारणाय नमः ओं अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ओं विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाज्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किनीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ओं गन्धमादनशैलस्ताय नमः वों लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ सूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुराचिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः वं वाद्यमैनाकपूजिताय नमः ॐ कबलीकृतमाताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महारावनमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवननगाहत्रे नमः ॐ सुचये नमः ॐ वाङ्मिने नमः ॐ दृढव्रताय नमः ॐ ं प्रमदनाय नमः ओं हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ओं शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकदालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वज्रदंष्ट्राय नमः ॐ वज्रनकाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ ओं ब्रह्मास्त्रविनिवारकाय नमः ॐ पादध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जम्बवत्प्रीतिवर्दनाय नमः ॐ सीतासमेत श्रीरामपादसेवादुरन्धराय नमः